सः ॐ भूः ॐ भुवः ॐ स्वः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं वा। ॐ स्वः ॐ भुवः ॐ भूः ॐ सः ॐ जुं ॐ हों ॐ ॐ नमस्ते रुद्रमन्यव उदोदिगमे नमः बाहुभ्यामुदये नमः। हस्ते विवर्गस्तवे शिवाङ्गीरिदाङ्गुरुमाहि भूषेः पुरुगञ्जगद। ओम शिवनवसात्मकसच्छापदामसिद्धानः सर्वं जगदेशमधुष्मनासदा। अद्यमोचति पिता प्रथमो दिव्यभिकः अहिश्च सर्वाञ्जं सर्वाञ्च जातुधन्योधराजीः परास्व। असहस्रामरुणवतु बभ्रुः समुद्रः जयतेन भूरुद्रापीतदीक्षश्रिताः सहस्रसो मेघो भैरवः। असौ जोपसर्पति नीलग्रीवो विलोहितः उदयनं गोपाद्रेषन्नद्रेषन्नुदहार्जः सदृष्टो प्रियादिनः। नमो नीलबलिवाय सहस्राक्षाय मीनुखे अथो जिनसुष्मानुहन्तेभ्यो करं नमः। नमोञ्जधन्वनस्त्वं वयोरध्वर्यं मा जास्यते हस्तैकवापरदा भगवप्पा। विजयन्तनः कपर्दिनो विशल्यबाणवानुरा महेशन्नस्य ऐकवाभुरशनिगङ्गलेः। जातेः निर्मितुषमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमेक्ष्म्या परिभुजन्। परिते धर्मनो हेतरस्मान् गणत विश्वतः अथो जगदस्तवारिस्मन्निदेहितं मा। मम तद्यतनुष्टगोरराक्षसते कुते निसर्ज सल्याणां मुखासि पुनः सुमना भव। नमस्त आयुधायानागत विष्णवे उभभ्यमदते नमो बाहुभ्यन्तर्धन्वने। मानो महानमदमानो अर्भकं मानो उक्षन्तमदमानो उक्षतं मा मानोपदेः पितरं मोदमातरं मानः प्रियस्तन्वो रुद्ररीरिकः। मानसो केतने मानायुतमानो गोकुमानो स्वे गुरीरिकः मानो भीरानुद्रभामिनो पदेर्भक्मन्तः सन्तित्वा हवामहे। नमो हिरण्यभावे सेनान्यदि सञ्जपदये नमो नमो वृक्षेभ्यो वृकेशेभ्यः पशूनां पतये नमो नमः सकपिञ्जराय द्वितीमदे पथीनां पतये नमः। नमो भव्यसर्गे धृणानपदे नमो नमो भवस्ये जगदम्पदे नमो नमो रुद्राय गगनक्षेत्राणपदे नमो नमः सूताय हन्ते बलानम्पदे नमः। नमो रोहिताय स्तब्धये वृक्षाणां पतये नमो नमो भवन्ते वारिवस्कृताय उगदीनां पतये नमो नमो मन्त्रिणे वाणिज्य कक्षाणां पतये नमो नमः उच्चर्गोखाय क्रन्दपत्तीनां पतये नमः। नमः कृष्णाय ते धावते सुतनापदे नमो नमः सहमाने निव्यधनव्यधिनीनपदे नमो नमो निखङ्गने ककुवस्तेनानपदे नमो नमो निचरवे परिचरारण्यानपदे नमः। नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गने उगदपदस्करणां पतये नमो नमः श्रीकाभ्यो जिकाघोषभ्यो मुषणां पतये नमो नमो सिमद्भ्यो नक्तञ्चरभ्यो विक्रेन्दानां पतये नमः। नमः उष्णैखिणे गिरिजनकुलञ्जानपदे नमो नमः इकुमद्भ्यो धन्वाभ्यश्च वो नमो नमः अधन्वानिभ्यः प्रतिदधानिभ्यश्च वो नमो नमः आयशभ्यो छद्भ्यश्च वो नमः। ॐ नमो विसृतेभ्यो विद्येभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः सेयादेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमः। नमः सभभ्यः सभपतिभ्यश्च वो नमो नमो स्वेभ्यो सपतिभ्यश्च वो नमो नमः अभ्यधिनेभ्यो विधिन्नेभ्यश्च वो नमो नमः गुणभ्यस्त्रिभुवतीभ्यश्च वो नमः। नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो ग्रत्सभ्यो ग्रत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः। नमः सेनभ्यः सेननिभ्यश्च वो नमो नमो रथिभ्यो रथिभ्यश्च वो नमो नमः चन्द्रेभ्यः सङ्गृहीतृभ्यश्च वो नमो नमो महद्भ्यो हर्भगेभ्यश्च वो नमः। नमस्तक्षभ्यर्दकारभ्यश्च वो नमो नमः कुलालभ्याग्रमारभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्टेभ्यश्च वो नमो नमः स्वनिभ्यो मृगेभ्यश्च वो नमः। नमः स्वभ्यः स्वपतिभ्यश्च वो नमो नमो भुवय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कपर्दिने जुगेशाय च नमः सहस्राक्षाय च तदन्वने च नमो गिरिशाय च शिवविष्टाय च नमो मे दुष्टमाय च गुमदे च नमो वृषभाय च वामनाय च नमो बृहत च वरखीयस्य च नमो वृद्धाय च वृद्धे च नमो उग्राय च प्रथमाय च नमः आसवे जाजिराय च नमः शीघ्र्याय च शीभ्याय च नमः उर्म्याय च वसुन्याय च नमो नादीयाय च द्वितीयाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरजाय च नमो मध्यमाय च अवगल्भाय च नमो जघन्याय च वन्याय च नमः सोभ्याय च प्रतिसर्जाय च नमो जम्याय च क्षम्याय च नमः श्लोक्याय च वसन्याय च नमः उर्वर्जाय च कल्याय च नमो वन्याय च वोक्षाय च नमः सर्वान्तप्रस्रवाय च नमः सुगणाय च सुरथाय च नमः सूराय च भेदिने च नमो मेमिने च गमजने च नमो ब्रह्मणे च वरूधिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो वैष्णव च परमरेशाय च नमो निखङ्गणे च घोरीपदे नमस्ते खवे च युधिने च नमः स्वायुधाय च धन्वने च नमः श्रुत्याय च विद्याय च नमः काट्याय च नित्याय च नमः कुल्याय च सरस्याय च नमो नादे च वैषन्दाय च नमः गोप्याय च वट्याय च नमो रुद्ध्याय च दव्याय च नमो मेघ्याय च विद्युत्याय च नमो वृख्याय च वृख्याय च नमो वात्याय च रम्याय च नमः वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्कवे च वसुपतये च नमो उग्राय च भीमाय च नमो ग्रे वधाय च दूरे वधाय च नमः हन्त्रे च हनीय च वक्ष्यभ्यो ऋकेशभ्यो नमस्ताराय नमः सम्भवाय च मयो भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवधराय च नमः पारजाय च द्वारजाय च नमः प्रान्तरणाय चोत्तरणाय च नमः तीर्थ्याय च बल्याय च नमः सख्याय च भिन्याय च नमः सकन्याय च प्रपाच्याय च नमः किकुशलाय च क्षेणाय च नमः कपर्दिने च पुलस्ताय च नमः हिरण्याय च प्रपथ्याय च नमो वरज्याय च गोष्ठ्याय च नमः स्तव्याय च गहेज्याय च नमो रदज्याय च निहव्याय च नमः काट्याय च गहुरेशाय च नमः सुख्याय च हृद्याय च नमः पाकुसभ्याय च रजस्याय च नमो लोप्याय च लप्याय च नमः उर्व्याय च सुर्व्याय च नमः पारणाय च पारणसदाय च नमोद्गोरमाणाय च विघ्नते च नमः आकिदते च प्रथिदते च नमः इकुकृद्भ्यो धनकिवश्च वो नमो नमो वः किरकेभ्यो। दैत्यभ्यो नमो उष्णत्यभ्यो नमः निरलेभ्यः लाभेन्द्रसस्पदे दरिद्रनीललोहित आसां प्रजानामेकं पशूनां मा भेर्मारुमोचनः किञ्चना ममदा एवा रुद्राय तपसे कवर्दिने स्वेद्वीराय भुवनामहे मदीः तथा समसोऽधिपदे चत्पदे विश्वं पुष्टं ग्राम्यस्मिन्ननगरं जाते रुद्र शिवातनोः शिवा विश्वाः भेकजे शिवारुतस्य भेकजे मृडजीवसे रुद्रसिंहेर्वणतो परत्वे खसधर्मदृघायोः अवस्थिरा मध्वद्भ्यस्तनुगमीड्वस्तो कायतनाय मृड दुष्टमसि वतमसि मौनः सुमना भव परमय वृक्ष आयुधन्विदय कृतिं वसान आचरमिजागं बिभृदागहे विकिरिद्रविलोहितनमस्ते अस्तु भगवः भगवः शास्त्रे सहस्रगोहेतयो सहस्राणि सहस्रशो बहवस्तव हेतयः तासामीशानो भगवः प्राचीना मुखाकृते असङ्ख्याता सहस्राणि चेरुदाद्भूम्यं तेहागुसहस्रयोजनेव धन्वानि धन्मसे अस्मिन् महतमे अन्तरिक्षे भवाहले एकाङ्गुसहस्रयोजनेव धन्वानि धन्मसे नीलग्रीवाः श्रीगन्धादिवभूरुद्रमुपसृताः तेखागुसहस्रयोजनेव धन्वानि धन्मसे नीलग्रीवाः श्रीगण्डा सर्वाधः क्षमाचराः तेखाङ्गुसहस्रयोजनेव धन्वानि धन्मसे वृक्षभुसपिञ्जरा नीलग्रीवाभिलोहिताः तेखागुसहस्रयोजनेव धन्वानि धन्मसे भूतानाम् अधिपतयो विशिखासः कपर्दिनः तेखाङ्गुसहस्रयोजनेव धन्वानि धन्मसे जयपथां पथिरक्षय एल्वृद आयुर्दः तेखागुसहस्रयोजनेव धन्वानि धन्मसे चेतीर्थानि प्रचलन्ति सृगाः हस्तानि कङ्गिणः तेखाङ्गुसहस्रयोजनेव धन्वानि धन्मसे जन्मे गोविध्यन्ति पात्रे किमदोचनान्न तेखाङ्गुसहस्रयोजनेव धन्वानि धन्मसे च एतावन्तश्च भूयाङ्गुसस्तति सुरुद्राविदस्तिरे तेखाङ्गुसहस्रयोजनेव धन्वानि धन्मसे नमोस्तोत्रेभ्यो जयद्विवेकं परेकिमिगवः तेभ्यो दशप्राचीर दशदक्षिणा दशवृदे चर दशर्दे चर दशर्द्वाः तेभ्यो नमोऽस्तु तेन वन्दते न मृडयन्तु ते धन्विग्मतश्च नो द्वेष्टितमेघाञ्जम्बे नमोस्तोत्रेभ्यो चन्द्रश्रीकाम्बादैकवः तेभ्यो दशप्राचीर दशदक्षिणा दशप्रतीचिर दशोदिचिर दशर्द्वाः तेभ्यो नमोऽस्तु तेन वन्तु तेन मृडयन्तु ते जन्विगमोजश्च नो द्वेष्टितमेघाञ्जम्बे दद्मः नमोऽस्तु रुद्रेभ्यो जय पृथिव्यं जयघामन्नमिगवः तेभ्यो दशप्राचीर दशदक्षिणा दशवृदे चर दशर्दे चर दशर्द्वाः तेभ्यो नमोऽस्तु तेन वन्तु तेन मृडयन्तु ते धन्विग्मतश्च नो द्वेष्टितमेघाञ्जम्बे दद्मः ॐ ॐ ॐ जों ॐ सः ॐ भूः ॐ भुवः ॐ स्वः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं।